द्वादशोत्तरशततमः सर्गः विभीषणविलापः। भ्रातरं निहतं दृष्ट्वा शयानं रामनिर्जितं शोकवेगपरीतात्मा विललाप विभीषणः। वीरविक्रान्तविख्यात विनीतनयकोविद महार्हशयनोपेत किं शेषे ध्यहतो भुवि। विक्षिप्य दीर्घौ निश्चेष्टौ भुजावङ्गदभूषितौ मकुटेनापवृत्तेन भास्कराकारवर्चसा। तदिदं वीरसम्प्राप्तं मया पूर्वं समीरितं काममोहपरीतस्य यत्तेन रुचितं वचः। यन्न दर्पात् प्रहस्तो वा नेन्द्रजित्ना परे जनाः न कुम्भकर्णोतिरतः नातिकायो नरान्तकः। न स्वयं त्वममन्येथाः तस्योदर्को यमागतः गतस्येतु सुनीतानां गतो धर्मस्य विग्रहः। गतसत्त्वस्य संक्षेपः प्रस्तावानां गतिर्गता आदित्यः पतितो भूमौ मग्नस्तमसि चन्द्रमाः। चित्रभानुः प्रशान्तार्चिः व्यवसायो निरुद्यमः अस्मिन् निपतिते भूमौ वीरे शस्त्रभृताम्बरे। किं शेषमिव लोकस्य हतवीरस्य साम्प्रतं रणे राक्षसशार्दूले प्रसुप्त इव पांसुषु। धृतिप्रवालप्रसहाग्रपुष्पः तपोबलशौर्यनिबद्धमूलः रणे महान् राक्षसराजवृक्षः सम्मर्दितो राघवमारुतेन। तेजो विषाणकुलवंशवंशः कोपप्रसादापरगात्रहस्तः इक्ष्वाकुसिंहावगृहीतदेहः सुप्तक्षितौ रावणगन्धहस्ति। पराक्रमोत्साहविजृम्भितार्चिः निःश्वासधूमस्वबलप्रतापः प्रतापवान् संयति राक्षसाग्निः। निर्वापितो रामपयोधरेण सिंहक्षलाङ्गूलककुद्विषाणः पराभिजिद्गन्धनगन्धहस्ति। रक्षो वृषश्चापलकर्णचक्षुः क्षितीश्वरव्याघ्रहतो वसन्नः। वदन्तं हेतुमद्वाक्यं परिमृष्टार्थनिश्चयं रामशोकसमाविष्टम् इत्युवाच विभीषणं। नायं विनष्टो निश्चेष्टः समरे चण्डविक्रमः अत्युन्नतमहोत्साहः पतितो यमशङ्कितः। नैवं विनष्टा शोच्यन्ते क्षत्रधर्ममवस्थिताः वृद्धिमाशंसमाना ये निपतन्ति रणाजिरे। येन सेन्द्रास्त्रयो लोकाः त्रासिता युधि धीमता तस्मिन् कालसमायुक्ते न कालः परिशोचितुम्। नैकान्तविजयो युद्धे भूतपूर्वः कदाचन परैर्वाहन्यते वीरः परान्वाहन्ति संयुगे। इयं हि पूर्वैः सन्दिष्टा गतिक्षत्रियसम्मता क्षत्रियो निहतः सङ्ख्ये न शोच्य इति निश्चयः। तदेवं निश्चयं दृष्ट्वा तत्त्वमास्थाय विज्वरः यदिहानन्तरं कार्यं कल्प्यं तदनुचिन्तय। तमुक्तवाक्यं विक्रान्तं राजपुत्रं विभीषणः उवाच शोकसन्तप्तः भ्रातुर्हितमनन्तरं। योऽयं विमर्देषु न भग्नपूर्वः सुरैः समेतैः सह वासवेन भवन्तमासाद्यरणे विभग्नः। वेलामिवासाध्य यथा समुद्रः अनेन दत्तानि सुपूजितानि भुक्ताश्च भोगानि भृताश्च भृत्याः धनानि मित्रेषु समर्पितानि वैराण्यमित्रेषु च यापितानि।
एषो हिताग्निश्च महातपाश्च वेदान्तकर्मसु चाग्रवीर्यः एतस्य यत्प्रेतगतस्य कृत्यं तत्कर्तुमिच्छामि तव प्रसादात् स तस्य वाक्यै करुणैर्महात्मा सम्बोधितः साधु विभीषणेन आज्ञापयामास नरेन्द्रसूनुः स्वर्गीयमादानमदीनसत्त्वः मरणान्तानि वैराणि निर्वृत्तं न प्रयोजनम् क्रियतामस्य संस्कारः ममाप्येष यथा तव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे विभीषणविलापो नाम द्वादशोत्तरशततमः सर्गः।